समर्पयामि मुखे आचमनीं समर्पयामि ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमां जगदेवताः स्थिरं नैः दृष्टमोऽस्तनोभिः विषेमदेव हीनयुतायोः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न स्लाब्धो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्ति त्वमेव केवलं भवतासिः त्वमेव केवलं भवतासिः त्वमेव सर्वं साक्षात् आत्मात्मनित्यं सत्यं लक्ष्मी अवतर्माम् अववक्तारं माम् अवश्रोतारं माम् अवधातारं माम् अवधातारं माम् अवानुचारमोशिषं मः अवपादम् अवचोर्भाताहाद अवाधराताहाद तरुतो मां वायि वायि सुमन्दाहाद तं वाङ्गमयस्तं चिन्मयः तमानन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दादियोषिः तं प्रत्यक्षं ब्रह्माशिः तं ज्ञानमयो विज्ञानमयोषिः सर्वं जगतं त्रयातीतः तं कालत्रयातीतः तं मूलाधारस्य दोषविद्यमः तं शक्तित्रयात्मकाः तं योगिनोः ध्यायन्नित्यं तं ब्रह्मास्तं विष्णुस्तं रुद्रास्तं इन्द्रास्तं अग्निस्तं वायुस्तं सूर्यास्तं चन्द्रमास्तं ब्रह्मपूर्वस्वम्रादिन्पूर्वमुक्षाय वर्णादिन् तथन्तर्मात्रस्वारवर्तनाः अर्धेन्द्रसितं कालेन रुद्धं ध्यानमः संहिता सिद्धिः एषा विदेशविद्यः गणकऋषिः गायत्री श्रीतः गणपतिदेवताम् ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं करिमः रत्नं पूर्णं रक्तगन्धामृतं पुष्पैस्फूर्णितं भक्तात्मनं देवं च तथामस्तुमः आविर्भूतं च सृष्टादे पुरुषादे नमोऽस्तुते नमस्ते अस्तुलं भूतराय एकदन्ताय विघ्नविनाशिने शिवसुधा श्रीवृतमूर्तये नमः मधुमनिषे मधुगनिषे मधुक्षामि मधुराजगोषदृजन्याः मनुष्यरुत्तमा देवावन्तशोभाय मित्रोरमन्तु ॐ शान्ति शान्ति शान्तिः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यमतुदैश्वे नमः नमस्ते सुधन्वने बाहुभ्यां कृते नमः यातो विश्वसमाजमं भवते धनः शिवाय यातो दयानो रुद्रमुर्यः याते रुद्रशिवातनो होरामाक्षयातु धान्याः असो यस्ताम्रोरसूल्यः यशेमाकृद्राविः सुतानि विश्वाभूतानि स्वदृष्टोपदयान्नाः नमोऽस्तु देवाय सहस्राक्षाय विरुद्धेः मदो ये सर्वाणो हृदयभ्यो कर्णमाः प्रपञ्चनिर्मनस्वमुनिर्यामः याश्रयस्ता शावता भगवः अवदद्य धनस्तव्यो सहस्राक्षतेश्वरेः निशर्यल्यानामुखाशो न पुन्नाभवाः विच्छन्नाशिल्यो बाणमागदाः अनेकनेक आवरस्य निशिन्दिः याते हेतुर्मस्ते भगवते धनोः तयास्मानविष्णय वैवियाः नमस्ते स्वधानादुराधृतमेः स्वाभ्यां बाहुभ्यां धर्मणेः परिदे धर्मो हेतुरस्माब्दोः अतो पुरन्दाय रिकामे राधाय राधाय रुद्राय नीलकण्ठाय मृत्युञ्जय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमो नमः श्रीमन्स्वामी समर्थाय नमो नमः नमो हिरण्यभावे देनानिर्जान्यवदय नमो नमो वृक्षभ्यो हरिकेशभ्यो पुष्णामदय नमो नमो स्वस्तिञ्जराय ऋषिपदेवतीनां वदय नमो नमो भक्तिजाय विद्याधिनीनां वदय नमो नमो हरिकेशाय कवीनां वदय नमो नमो वृष्णविदाय धावदे सुन्दरां वदय नमः नमः सह मानाय व्याधिनीनां वदय नमो नमो भगवाय निहिङ्गणसेनानां वदय नमो नमो निशिङ्गणे नमो सुत्रादिभ्यो निदाभ्यो सद्धो वृषतां वदय नमो नमो समद्धो नष्टञ्जलवृन्दानां वदय नमो नमो विष्णो नमो नमो आतन्वानेभ्यो प्रतिदानमेशो नमो नमो आयेषद्भ्यो विश्रुतवेशो नमो नमो सद्यविद्यद्वेशो नमो नमो आश्रयेभ्यो राजपदवेशो नमो नमो गणेभ्यो गणपतिवेशो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो नमो नमो महद्भ्यो श्रीवेशो नमो नमो हृदयभ्यो रथपतिवेशो नमो नमो हृदयभ्यो रथपतिवेशो नमो नमो सेनाभ्यां सेनावेशो नमो नमो शत्रुभ्यो संकृतवेशो नमो नमो दक्षभ्यो तथारभ्यो नमो नमो बुधारभ्यो परमारभ्यो नमो नमो प्रतिष्ठेभ्यो निनाथेशो नमो नमो विश्वधन्वकृतेभ्यो नमो नमो मृगभ्यो
पतिभ्यो नमो नमः शिवाभ्यो शिवपतिभ्यो नमः